ओम नमो भगवते वासुदेवाय अथ त्रिपंचाशत्तमोऽध्यायः श्रीशुक उवाच वैदर्भ्या सतु संदेशं निशम्य यदुनन्दनः प्रगृह्य पाणिना पाणिं प्रहसन्निदमब्रवीत् श्री भगवान उवाच तथाहमपि तच्चित्तो निद्रां च न लभे निशि वेदाहं रुक्मिणा द्वेषान् ममोद्वाहो निवारितः तामानयिष्य उन्मथ्य राजन्यापसदान् मृधे मत्परामनवद्याङ्गी मेधसोऽग्निशिखामिव श्रीशुक उवाच उद्वाहर्क्षं च विज्ञाय रुक्मिण्या मधुसूदनः रथः संयुज्यतामाशु दारुकेत्याः सारथिं स चाश्वैः शैव्यसुग्रीवमेघपुष्पवलाहकैः युक्तं रथमुपानीय तस्थौ प्राञ्जलिरग्रतः आरुह्य स्यन्दनं शौरिः द्विजमारोप्य तूर्णगैः आनर्तादेकरात्रेण विदर्भानकमध्ययैः राजा सकुण्डिनपतिः पुत्रस्नेहवशं गतः शिशुपालाय स्वां कन्यां दास्यन् कर्माण्यकारयत् पुरं संवृष्टसंसिक्तमार्गरथ्या चतुष्पथं चित्रध्वजपताकाभिः तोरणैः समलङ्कृतं स्रग्गन्धमाल्याभरणैः विरजोऽम्बरभूषितैः जुष्टं स्त्रीपुरुषैः श्रीमद्गृहैरगरुधूपितैः पितॄन् देवान् समभ्यर्च्य विप्रांश्च विधिवन् नृप भोजयित्वा यथा न्यायं वाचयामास मङ्गलम् सुस्नातां सुदतीं कन्यां कृतकौतुकमङ्गलाम् अहतां शुकयुग्मेन भूषितां भूषणोत्तमैः चक्रुः सामर्ग्यजुर्मन्त्रैः वध्वा रक्षां द्विजोत्तमाः पुरोहितोऽथर्वविद्वै जुहाव ग्रहशान्तये हिरण्यरूप्यवासांसितिलांश्च गुडमिश्रितान् प्रादाद्धेनूश्च विप्रेभ्यो राजा विधिविदां वरः एवं चेदिपति राजा दमघोषः सुताय वै कारयामास मन्त्रज्ञैः सर्वमभ्युदयोचितं मदच्युद्भिः गजानीकैः स्यन्दनैर्हेममालिभिः पत्यश्वसङ्गुलैः सैन्यैः परीतः कुण्डिनं ययौ तं वै विदर्भाधिपतिः समभ्येत्याभिपूज्य च निवेशयामासमुदा कल्पितान्यनिवेशने तत्र साल्लोजरासन्धो दन्तवक्त्रो विदूरथः आजग्मुश्चैद्यपक्षीयाः पौण्ड्रकाद्याः सहस्रशः कृष्णरामद्विषो यत्ताः कन्यां चैद्याय साधितुं यद्यागत्य हरेत् कृष्णो रामाद्यैः यदुभिर्वृतः योत्स्यामः संहतास्तेन इति निश्चितमानसाः आजग्मुर्भूभुजः सर्वे समग्रबलवाहनाः श्रुत्वैतद्भगवान् रामो विपक्षीयनृपोद्यमं कृष्णं चैकं गतं हर्तुं कन्यां कलहशङ्कितः बलेन महता सार्धं भ्रातृस्नेहपरिप्लुतः त्वरितः कुण्डिनं प्रागाद्गजाश्वरथपत्तिभिः भीष्मकन्यावरारोहाकाङ्क्षन्त्यागमनं हरेः प्रत्यापत्तिमपश्यन्ति द्विजस्याचिन्तयत्तदा अहोत्रियामान्तरित उद्वाहो मेऽल्पराधसः नागच्छत्यरविन्दाक्षो नाहं वेत्म्यत्र कारणं सोऽपि नावर्ततेऽद्यापि मत्सन्देशहरो द्विजः अपि मय्यनवद्यात्मा दृष्ट्वा किञ्चिज्जुगुप्सितं मत्पाणिग्रहणे नूनं नायाति हि कृतोद्यमः दुर्भगाया न मेधात नानुकूलो महेश्वरः देवी वा विमुखा गौरी रुद्राणी गिरिजा सती एवं चिन्तयति बाला गोविन्दहृतमानसा न्यमीलयत कालज्ञानेत्रे चाश्रुकलाकुले एवं वध्वाः प्रदीक्षन्त्या गोविन्दागमनं नृप वाम ऊरुर्भुजो नेत्रम् अस्फुरन् प्रियभाषिणः अथ कृष्णविनिर्दिष्टः स एव द्विजसत्तमः अन्तःपुरजतीं देवीं राजपुत्रीं ददर्शः सा तं प्रकृष्टवदनमव्यग्रात्मगतिं सती आलक्ष्यालक्षणाभिज्ञा समपृच्छच्युजिस्मिता
तस्य आवेदयत प्राप्तं शशंस यदुनंदनं उक्तं च सत्यवचनमात्मोपनयनं प्रति तमागतं समाज्ञाय वैदर्भी हृष्टमानसा न पश्यन्ति ब्राह्मणाय प्रियमन्यन्ननामसा प्राप्तौ श्रुत्वा सदुहितुः उद्वाह प्रयक्षणोत्सुकौ अभ्ययात्तूर्यघोषेण रामकृष्णौ समर्हणैः मधुपर्कमुपानीय वासांसि विरजांसि सह उपायनान्यभीष्टानि विधिवत्समपूजयत् तयोः तयोर्निवेशनं श्रीमदुपकल्प्य महामतिः ससैन्ययोः सानुगयोः आतिथ्यं विदधे यथा एवं राज्ञां समेतानां यथा वीर्यं यथा वयः यथा बलं यथा वित्तं सर्वैः कामैः समर्हयत् कृष्णमागतमाकर्ण्य विदर्भपुरवासिनः आगत्य नेत्राञ्जलिभिः पपुस्तन्मुखपङ्कजम् अस्यैव भार्या भवितुं रुक्मिण्यर्हति नापरा असावप्यनवद्यात्मा भैष्म्याः समुचितः पतिः किञ्चित् सुचरितं यन्नस्तेन तुष्टस्त्रिलोककृत् अनुगृह्णातु गृह्णातु वैदर्भ्याः पाणिमच्युतः एवं प्रेमकलाबद्धा वदन्ति स्म पुरौकसः कन्या चान्तःपुरात् प्रागाद् भणैर्गुप्ताम्बिकालयम् पद्भ्यां विनिर्ययौ द्रष्टुं भवान्याः पादपल्लवं सा चानुध्यायती सम्यङ् मुकुन्दचरणाम्बुजं यदवाङ्मातृभिः सार्धं सखीभिः परिवारिता गुप्ता राजभटैः शूरैः सन्नद्धैरुद्यतायुधैः मृदङ्गशङ्खपणवास्तूर्यभेर्यश्च जघ्निरे नानोपहारबलिभिः वारमुख्याः सहस्रशः स्रग्गन्धवस्त्राभरणैः द्विजपत्न्यः स्वलङ्कृताः गायन्तश्चास्तुवन्तश्चा गायका वाद्यवादकाः परिवाद्यवधूं जग्मुः सूतमागधवन्दिनः आसाद्य देवी सदनं धौतपादकराम्बुजा उपस्पृश्य शुचिः शान्ता प्रविवेशाम्बिकान्तिकम् तां वै प्रवयसो बालां विधिज्ञा विप्रयोषितः भवानीं वन्दयाञ्चक्रुः भवपत्नीं भवान्वितां नमस्ये त्वाम्बिके भीक्ष्णं सुसन्तानयुतां शिवां भूयात्पतिर्मे भगवान् कृष्णः तदनुमोदताम् अद्भिर्गन्धाक्षुदैर्धूपैः वासस्रङ्माल्यभूषणैः नानोपहारबलिभिः प्रतीपावलिभिः पृथक् विप्रस्त्रियः पतिमतीस्तथा तैः समपूजयत् लवणापूपताम्बूलकण्ठसूत्रफलेक्षुभिः तस्यै स्त्रियस्ताः प्रददुः शेषां युयुजुराशिषः ताभ्यो देव्यै नमश्चक्रे शेषां च जगृहे वधूः मुनिव्रतमथ त्यक्त्वा निश्चक्रामाम्बिका गृहात् प्रगृह्य पाणिना भृत्यां रत्नमुद्रोपशोभिना तां देवमायामिव वीरमोहिनीं सुमध्यमां कुण्डलमण्डिताननां श्यामां निदम्बार्पितरत्नमेखलां व्यञ्जस्तनीं कुन्दलशङ्गितेक्षणां शुचिस्मितां बिम्बफलाधरद्युदिशोणायमानद्विजकुन्दकुट्मलां पदाचलन्तीं कलहंसगामिनीं शिञ्जत्कला नूपुरधामशोभिना विलोक्य वीरा मुमुहुः समागता यशस्विनस्तत्कृतहृच्छयार्दिताः यां वीक्ष्यते नृपदयः तदुदारः सव्रीडावलोकहृतचेतस उज्झितास्त्राः पेतुः क्षितौ गजरथाश्वगदा विमूढा यात्राच्छलेन हरयेऽर्पयतीं स्वशोभाम् सैवं शनैश्चलयती चलपद्मकोशौ प्राप्तिं तदा भगवतः प्रसमीक्षमाणा उत्सार्य वामकरजैः अलकानपाङ्गैः प्राप्तान् हृयैक्षतनृपान् ददृशे अच्युतं सा तां राजकन्यां रथमारुरुक्षतीं जहारकृष्णो द्विषतां समीक्षतां रथं समारोप्य सुपर्णलक्षणं राजन्यचक्रं परिभूय माधवः ततो ययौ रामपुरोगमैः शनैः शृगालमध्यादिव भागहृद्धरिः
तम मानिनः स्वाभिभवं यशक्षयं परे जरासंधवशा नसेहिरे अहोधिगस्मान् यश आत्तधन्वनां गोपैर्हृतं केसरिणां मृगैरिव श्रीहरये नमः। इति श्रीमद्भागवते महापुराणे दशमस्कन्धे उत्तरार्धे रुक्मिणीहरणं नाम त्रिपञ्चाशत्तमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।